कृपा कर गुरुदेव बिनाई, जो सतबार पाठ करे कोई, छूटई बंदी महासुख होई, जो यह पढ़ई हनुमान चालीसा, इह सिद्धि साखी गौरीसा। तुलसीदास सदा हरि चेरा, कीजै नाथ हृदय मनेरा। पवन तनय संकट मंगल मूर्ति रूप, राम लक्ष्मण सीता सहित, हृदय बसहु सुर भूप। काल संहार त्रिलोक भयहिं बिहारो, ताहिं सुत सब भई जग कोई, संकट काहु ना कंटारो। जो हनुमानि करि बिनती तब, छाड़ि दिअ रबि कष्ट निवारो। तुअ जानत जगत कपि, संकट मोचन नाम तिहारो। बालिदास कवि सब सिद्धि, जात महाप्रभु पंथ निहारो। चौकी महामुनि शाप दिअ तब, जाहिं मुख विचार विचारो। कहि जोड़ प्रजा महाप्रभु, सो तुम दास सुख निहारो। अंगद संग ज्ञान खोज कपीस भयिन उचारो। जीवित नाम चिर जुगि न सुधि लागिया बहुधारो। हेरि जगत अशेष कृपाल, रामदूत राम रामचंद्र राक्षस भय संकट भारो। आनि कवच तब हनुमान, जो बंधन करे सूत्र निवारो। बंधु समेत जब रावण, लहि रघुनाथ पाताल सिधारो। देबहिं बुद्धि बलि विश्व बलि, देव सोइ मिलि मंत्र विचारो। जाय सहाय भय तबहिं हर संसार। काज बड़ कोन संकट मोर करिबो, जो तुम शरण जात विचारो। बेगि हर हनुमान महाप्रभु, जो कुसंकट हय हमारो। कोन जानते जगत कपि, संकट मोचन नाम तिहारो। लाज लालच न जन जन जो भवाब्धि कन दाय, भई शोक बिनाशिने भक्त मानुं संशय। बलदेवाय नमः महोदधि पुरस्थाय, मणिशृंग निवासिने मोक्ष रोगाशाय बलदेवाय नमः। ओम भवाब्धि कनधाय भई शोक विनाशिने भक्त मानुं संशय बलदेवाय नमः। मधुदधि पुरस्थाय, मणिशृंग निवासिने मोक्ष रोगणाशाय बलदेवाय नमः। ओम भवाब्धि कनधाय भई शोक विनाशिने भक्त मानुं संशय बलदेवाय नमः। मधुदधि पुरस्थाय, मणिशृंग निवासिने मोक्ष रोगणाशाय बलदेवाय नमः। ओम त्र्यंबकं यजामहे सुगन्धि पुष्टिवर्धनं, उर्वारुकमिव बन्धनात् मृत्युर्मुक्षीयमामृतात्। ओम त्र्यंबकं यजामहे सुगन्धि पुष्टिवर्धनं, उर्वारुकमिव बन्धनात् मृत्युर्मुक्षीयमामृतात्। ओम त्र्यंबकं यजामहे सुगन्धि पुष्टिवर्धनं, उर्वारुकमिव बन्धनात् मृत्युर्मुक्षीयमामृतात्। ओम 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 ओम। ओम गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वरं, गुरु साक्षात् परं ब्रह्म, तस्मै श्री गुरवे नमः। ध्यानमूलं गुरुमूर्ति, पूजामूलं गुरुपदं, मन्त्रमूलं गुरुवाक्यं, मुख्यमूलं गुरुकृपा। अखण्डमण्डलाकारं व्याप्तं चराचरं, तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं, द्वन्द्वातीतं गगनसदृश्यं तत्त्वमस्यादिलक्ष्यम्। एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं, भवातीतं त्रिगुणरहितं सद्गुरुं तं नमामि, सद्गुरुं तं नमामि, सद्गुरुं तं नमामि। अथ ओंकार मंत्र, गायत्री छंद। परमात्मा ऋषि अंतर्यामी देवता, अंतर्यामी प्रीति अर्थे, ईश्वर प्राप्ति अर्थे, सेवा साधना वृद्धि अर्थे जपे विनियोग। हरि ओम। हरि ओम। हरि ओम। हरि ओम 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 आ हरि ओम हरि ओम हरि ओम हरि ओम हरि ओम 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 आ हरि ओम हरि ओम हरि ओम हरि ओम हरि ओम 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 आ ओम अखण्डमण्डलाकारं व्याप्तं येन चराचरं, तत्पदं दर्शितं येन। तस्मै श्रीगुरवे नमः। शुक्लाम्बरं धरं विष्णुं शशिवर्ण चतुर्भुजं प्रसन्नवदनं ध्याये सुरचनभुजन्तये। नारायण नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं चैव ततो जयमुदीरये। व्यासं वसिष्ठनप्तारं सप्ते पत्रमकर्मसं पराशरं वन्दे शुभदादं तपनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वसिष्ठाय नमो नमः। अचतुर्भद्रमा दिवाकर परहरि यावलोचन शम्भो भगवान् बादरायण नमो देवादं नमो देवादं। धनुभवस्य वेदव्यास ऋषि अनुवादिनि छन्दसि नरकृति परं ब्रह्म सुतवर्ष हरिदेवता बीजं परित्राणाय साधूनां विनाशाय च दुष्कृतामिति शक्ति। ॐ तं सर्वेभ्यो मुखैशामसुरसुषुत्थानि स्थितिमध्यामोजरो ॐ कविपुराणमं ससदरमनोनयं मम अनुस्मृत्य अन्वय स्वरचापदं पवनोचति कनिष्ठं। ॐ उदमूलमुदसर्वं प्रागमिति गुणधान मध्य परकाण्ड बळ वासुदेव रथ सर्वतोजन सर्वदेव निद्रासित पदभाव तीर्थकुण्डधर श्रीपत्र सर्व सर्वाङ्गवन प्रसन्न वदन पीताम्बर आगवान शङ्ख चक्र साङ्गपद सर्वजेद्य साङ्ख्य सहस्रनाम पुरुषोत्तम ध्यानं पार्थाय प्रतिदान वदन स्वयं वासन पद्यामध्ये महाभारतम अद्यताम तवतनं बुद्धे कुलारविन्द जनता पदार्थज्ञान प्रतिभ प्रपन्न पारिजात तत्र वेत्रपाणि ज्ञान मुद्राय कृष्णाय गीतामृत नमः। सर्वनिर्दगाव दुग्धा गोपालानन्दन पार्थ वत्स सुधीर दुग्धं गीतामृतं महत् वसुदेव सुतं देवं कंस चाणूरमर्दनं देवकी परमानन्दं कृष्ण वन्दे जगद्गुरु विशोधभवन श्रुतिना गुरुकण्डवीरणादि कैवर्त केशव। ॐ पाराशर्य सौजमङ्गल गीतार्थ बन्धोत्कटं नानाज्ञानं प्रोफेसरं हरिकथा समन्दनावगीतं लोकेशं हर प्रत्यमानमुदा भूयात् भारत पङ्कजं कळिमर्दमुखं करोति वाचालं पङ्गुं गिरिं यत्कृपातमं वन्दे परमानन्द माधवं। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णु भवहरं सर्वलोकैकनाथं। च ब्रह्मा गणन्तरुद्रमरुतस्तनदिविस्त्वे वेदैः समवधानवस्थिनं न सा पश्यन्ति यं योगिनो यस्यान्त न विदु सुरासुरगुणा। देवाय तस्मै नमो, देवाय तस्मै नमो, देवाय तस्मै नमः। ॐ यत्र योगेश्वर कृष्ण यत्र पार्थो धनुर्धर तत्र श्रीविजयभूति भवानीति मति मम। अनन्या चिन्तयन्त मां ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहामि। କେତେ ମିକ୍ସଚର ଖାଉଛୁ କି?